ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैलस्य पश्चिमप्रदेशे कर्णाटकदेशे व्यावहारिके चन्द्रमानेन शालिवाहनशके प्रभवादे षष्ठी संवत्सराणां मध्ये स्वस्ति श्री 1947 श्री विश्वावसो नाम संवत्सरे दक्षिणायने वर्ष ऋतो श्रावण मासे कृष्णपक्षे बनकनामावास्यातिथौ अस्या शनिवासरयुक्तायां शुभ नक्षत्र शुभ योग शुभकरण एवं गुणा विशेषण विशिष्टिताया अस्या पूजाजमानस्य आदिशक्तिमण्डिम्बदेवीनां सकलभक्तादिजनानां च पूजा रुद्राभिषेकदां सेवा कर्तुरो सकल सद्भक्तादिगुणो सर्वसह कुटुम्बवर्गाणाम् अस्माकं क्षेमास्थैर्या धैर्या विजया अभयाम् अभ्युदया आयुः आरोग्यैश्वर्याभिवृद्ध्यर्थं धनकनकवस्तुवाहनादि चिन्तिता मनोरथफलप्राप्तिपूर्वका अग्निभया जलभया राजभया विषजन्तुभयवाहनादि संचारकाले कालं मृत्युकण्टका कालं मृत्यो रोगं मृत्यो अपमृत्यो सर्वरोगा सर्वदोष निवारणार्थं दैहिका कर्तव्यपूर्वकेन उद्योग क्षेत्रे व्यापार क्षेत्रे व्यावहारिक क्षेत्रे व्यवसाय क्षेत्रे कृषि क्षेत्रे शिक्षण क्षेत्रे सर्वकार्या दिने दिने उन्नतोन्नता अनुकूलता वृद्ध्यर्थं शुभ दिवसे पुण्यकाले आत्मनः मनस्सु शुद्ध्यर्थम् आत्मशुद्ध्यर्थम् अग्रोदका गंगा पूजा सकल विघ्न परिपालका कष्टकार्पण्यतलिसुतारका महागणाधिपति पूजा कार्या रुद्रकलश स्थापनादि आदिशक्ति जगन्माते जगज्जननी दुष्टशक्ति संहारिणी एल्लर मक्कळ तायि मण्णेम्मदेवी अम्मनवर दिव्य सानिध्य पूर्वक यथाशक्ति तथा भक्ति मनभक्ति पूर्वक रुद्राभिषेक फलपंचामृताभिषेक क्षीराभिषेक पुष्पालंकार कुंकुमार्चने धूपदीप नैवेद्य प्रसाद पूजा महामंगलारती प्रति तिंगळु अमावास्या यथाशक्ति रुद्राभिषेक प्रत्यर्थं दिने दिने उन्नतोन्नतानुकूलिता वृद्ध्यर्थं च पूजां च करिष्ये इति संकल्प्य अरह ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुराम् इमं मे गंगे यमुने सरस्वती शतद्रिस्त्वामकं सुचिता परुष्णयाम् असक्रिया मरुद्वते वितस्तयार्जीकीयेम् शृणय्या सुषोमया अस्मिन् मण्डले बिम्बे वा ॐ भुवः गायत्रीमावाहयामि ॐ भुवः सावित्रीमावाहयामि ॐ सवः सरस्वतीमावाहयामि ॐ भूर्भुवस्सवः गङ्गादेवतमावाहयामि स्थापयामि पूजयामि ध्यान आवाहनादि षोडशोपचार पूजां भवेयुः अरह ओम अनादि शाश्वतं शान्तं चैतन्यं चिस्वरूपकं चिदम्बं वृषभाकारं चिद्मस्मलिङ्गधारणं विभूतिं धारयामि दिव्यपरिमलगन्धं धारयामि अलङ्करणार्थे अक्षतां समर्पयामि नानाविधात्मकां परिमलपत्रपुष्पाणि समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी गौरीनारायणे नमोऽस्तुते गङ्गादेवताभ्यो नमः दिव्यरूपमाग्रापयामि देवी सुरेश्वरि भगवति गङ्गे त्रिभुवनतारिणि गरलतरङ्गे शङ्करमूल्यविहारिणि विमले तव मतिराजं तव मदकमले
भागीरथि सुखदायिनि माता तव जगमहिमा निगमे ख्याताम् नाहं जाने तव महिमानम् पाहि कृपामयि मुमग्नानम् नैवेद्यं षड्रसोपेतम् नानाभक्ष्मसमन्वितम् यदि क्षीरम् मृदोपेतम् नैवेद्यम् प्रतिगृह्यता नैवेद्यान्तरे कदलीफलनारिकेलपूगीफलताम्बूल नैवेद्यम् निवेदयामि नैवेद्यान्तरे शिरसाष्टाङ्गनमस्कारम् करोमि इष्टार्थकारुण्यसिद्धिरस्तु दीर्घमायुः अरह ओम वक्रतुंड महा ओम श्रीमन्महागणाधिपतये नमो नमः वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तभक्तानामेकदन्तमुपास्महे ॐ गजाननं भूतगणाधिसेवितं कपित्तजम्बोफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम् ॐ गणानां त्वा गणपतिगुम् अवामहे कविं कवीनामुपमश्रवस्तमम् तिष्ठराजं ब्रह्मणा ब्रह्मणस्पदः आनशृण्वन्नोत्तिभिस्सीदसादनम् अस्मिन् मण्डले बिम्बेवा ओम भवः ओम स्वः ओम भूर्भुवः स्वः महागणाधिपति देवतमावाहयामि स्थापयामि पूजयामि ध्यान आवाहनादिं षोडशोपचार पूजां भवेयुः भद्रां पुराय भजते अभयङ्कराय वीरभद्राय गणपाय नमस्तुभ्यं श्रीमन्महागणाधिपतये नमः गन्धद्वारं दुरादर्शा नित्यपुष्टाङ्गरीषिणीम् ईश्वरेकं सर्वभूतानं त्वामिहोपवये श्रियं दिव्यपरिमलकं दन्दारयामि अलङ्करणार्थे अक्षतां समर्पयामि नानाविधात्मक परिमलपत्रपुष्पाणि समर्पयामि अरह ओम गणेशाय नमः ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतुवे नमः ओम गणाध्यक्षाय नमः महागणाधिपतये नमो नमः कर्पूरमङ्गल मृदुदीपं दर्शयामि यापले नीर्यापल पुष्पयाश्च पुष्पान् पुष्पिणीं बृहस्पति प्रसोदास्तानवन्तद्भगमसः फलताम्बूलनैवेद्यं निवेदयामि नैवेद्यानन्तरे आचमनीं समर्पयामि शिरसाष्टाङ्गनमस्कारं करोमि अरह ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी गौरी नारायणि नमोऽस्तुते शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकवरं वन्दे मकाराय नमो नमः माता च पार्वता देवी पिता देवो परमेश्वर बान्धवः शिवभक्तश्च स्वदेशो भुवनत्रयम् अरह वो महालक्ष्मी महागौरी महाकालीं महासरस्वती रुद्रकलशदेवता प्रीत्यर्थम् अरह ओम कलशस्य मुखे रुद्रकण्ठे विष्णुसमष्टिताम् मूले तत्र स्थितो ब्रह्मा मध्ये मात्रो गणाश्वताम् कुक्षौ तु सागरः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथर्ववेदो सामवेदो अथर्वणः अङ्गैश्च सहिता सर्वे कलशं तो समाश्रिता
गायत्री चैव सावित्री शान्ति पुष्टे करी तथा आयान्तो मम शान्त्यर्थं दुरितक्षयकारकम् अस्मिन् मण्डले बिम्बे वावं भवः ओं सवः ओं भूर्भुवस्सवः रुद्रकलशदेवतमावाहयामि स्थापयामि पूजयामि दानपूर्णं जागञ्ज्योति निर्मलवादामनवे कर्पूरदारोतिं दानो निम्बुदाबीडीरे नरकवे प्राप्ते दानी कोलुडानाडीरे येना विषयता जन्मायं दुलिदालिङ्गಕ್ಕೆ देवाने गतियं दोमन मुट्टे बेळगिरे दानपूर्णं जागञ्ज्योतिं निर्मलवादामनवे कर्पूरदारोति अष्टावर्णದ ಸ್ಥೂಲವ ಈ ಮಾನವ ಜನ್ಮ ಹುಟ್ಟಿ ಬರುವುದೇ ದುರ್ಲಭವ ಹುಟ್ಟಾನೋ ಗುರು ಯಮಗೆ ಮಾಡಿದ ಫಲದಿಂದ ಹುಟ್ಟಿದ ಮಗುವಿಗೆ ಶಿವನೆಂದು ಕರೆಯಿರಿ ದಾನಪೂರ್ಣಂ ಜಾಗಂಜ್ಯೋತಿ ನಿರ್ಮಲವಾದ ಮನವೇ ಕರ್ಪೂರದಾರುತಿಂ ಪ್ರಾರ್ಥನಾ ಪೂರ್ವಕ ವೇದೋಪಕರಣ ಮಂತ್ರಾಕ್ಷತ ಪುಷ್ಪಾಂಜಲಿಂ ಸಮರ್ಪಯಾಮಿ शिरसाष्टांग नमस्कारं करोमि जय मंगलम जया जय नमः पार्वती पतये हर महादेव हर नमः पार्वती पतये हर महादेव शिव नमः पार्वती पतये हर हर महादेव आदिशक्ति जगन्मातु के वन्यम देवी माता की जय सर्वशांतिर्भवतु सर्वेष्टार्थकारुण्य सिद्धिरस्तु दीर्घमायुः आदिशक्ति वन्यम देवीना शुभ दिवसे पुण्यकाले बेलकनमावास्या पूजापेक्तेन यथाशक्ति तथा भक्ति मनभक्ति पूर्वक रुद्राभिषेक पूजा प्रारंभः अरह ओं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्ममान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो पूजा ಮಾಡಿ नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो आदिशक्ति देवताभ्यं नमः कर्पूरमङ्गलघृतं दर्शयामि धूपदीपानन्तरे आचमनीयं समर्पयामि पद्मकैकुलि ओम आतेः पितर्मरुताम् स्वं नमेः तुर्मानस्य सूर्यस्य सन्दृशो योयोताः अभिनो वीरो अर्वतिक्षमेत प्रजाये महिरुद्र प्रजाभिः विश्वात्मने नमस्तुभ्यं शम्भवे सर्वधिष्णवे रत्नसिंहासनं चारो ददामि शशिशेखराम् आदिशक्ति मन्यं देवताभ्यं नमः इत्यभिमुखीकरोमि विश्वात्मने नमस्तुभ्यं शम्भवे सर्वधिष्णवे रत्नसिंहासनं चारो ददामि शशिशेखरा आदिशक्ति मन्यं देवताभ्यं नमः रत्नसिंहासनं समर्पयामि अरह ओं
यद्भक्तिरेष सम्पर्कात् परमानन्दसम्भवः तस्मै ते चरणाब्जाय पाद्यं शुद्धाय कल्पये आदिशक्तिमन्यं देवताभ्यं नमः पादयोः पाद्यं समर्पयामि ॐ तापत्रयहरं दिव्यं परमानन्दलक्षणं तापत्रय विनिर्मुक्ति तवार्यं कल्पयाम्यहम् आदिशक्तिमन्यं देवताभ्यं नमः पादयोः पाद्यं समर्पयामि हस्तारविन्दयोः अर्घ्यमर्घ्यं समर्पयामि वेदानामपि वेदाय देवानां देवतात्मने आचमनं कल्पयामीश शुद्धानां शुद्धिहेतवे आदिशक्तिमन्यं देवताभ्यं नमः मुखाम्बुजे आचमनीयं समर्पयामि अरह ॐ सर्वकालस्य परिपूर्णसुखात्मने मधुपर्कं महादेव कल्पयामि प्रसीद मे मधुवातारुतायते मधुक्षरं तिसिन्धवः माध्वीन सन्तौषधीः मधुरक्तमुताशसा मधुमत्पातिवगं रुजः मदद्योरस्तु नः पिता मधुमानो वनस्पतिर् मधुमानस्तु सूर्यः मीराकी पूजा माडि माध्वीर्गावो भवन्तु नः आदिशक्तिमन्यं देवताभ्यं नमः मधुपर्केण स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि ध्यान आवाहनादि षोडशोपचारपूजां भवेयुः भोगभाग्यदा बलयೊಳಗೆ ಬಳಲಿ ಬಾಡದೆ ಇಳೆಯೊಳಗೆ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಜನುಮ ಜನುಮಗಳ ಕಾಟವವಿಲ್ಲ ಶಿವ ಭಕ್ತರಿಗೆ ನರಕ ಇಲ್ಲ ಜನುಮ ಜನುಮಗಳ ಕಾಟವವಿಲ್ಲ ಶಿವ ಶಿವ ಎಂದರೆ ಭಯವಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಆದಿಶಕ್ತಿ ಎಲ್ಲರ ಮಕ್ಕಳ ತಾಯಿ ಮಣ್ಯಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಕರ್ಪೂರ ಮಂಗಳ ಕೃತಿಂ ದರ್ಶಯಾಮಿ ಧೂಪದೀಪಾನಂತರೆ ಆಚಮನೀಂ ಸಮರ್ಪಯಾಮಿ अरह ॐ आप्यायस्व समेतु ते विश्वतस्वमरुष्णेयम् भवावादस्य सङ्गत तदित्रावणो अकारिशं विष्णोरुष्वस्य वाजिनः सुरतिनो मुखाकरत्प्रणायोगं शितारिषतो आदिशक्तिमन्यं देवताभ्यं नमः गोक्षीरेण स्थापयामि दधिक्रावणो अकारिशं विष्णोरुष्वस्य वाजिनः सुरभिना मुखाकरत्प्रणायोगं शितारिषतो आदिशक्तिमन्यं देवताभ्यं नमः गोदध्ना स्थापयामि तत्पुरुषमूलमन्त्रेण शुद्धोदकेन स्थापयामि अरह ॐ चक्रमसि ज्योतिरसि तेजोऽसि देव वत्सकृतोत्पुराम् तच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आदिशक्तिमन्यं देवताभ्यं नमः गोघृतेन स्थापयामि अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः अघोरमूलमन्त्रेण शुद्धोदकेन स्थापयामि अरह मधुवातारुतायते मदक्षरं तिसिन्धवः माध्वीनः सन्तौषधीः मधुरक्तमुताशसा मधुमत्पातिवगं वृजः मदद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमामस्तु सूर्यः माध्वीर्गावो भवन्तु नः आदिशक्तिमन्यं देवताभ्यं नमः मधुना स्थापयामि वामदेवमूलमन्त्रेण शुद्धोदकेन स्थापयामि स्वादपवस्व दिव्याय जन्मने स्वादरिन्द्राय सुहवे नाम्ने
स्वादरमित्राय वरुणाय वायुवे बृहस्पतये मधुमामदाभ्यः आदिशक्तिमण्डिं देवताभ्युं नमः शर्करय स्थापयामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्भवान् भवोद्भवाय नमः सद्यो जातमूलमन्त्रेण शुद्धोदकेन स्थापयामि शरणु शरणु जय दुर्गे सर्वशक्ति जगन्माते शरणु शरणु शिवे गौरी रक्षि सिंह सुखदाते शरणु शरणु जय दुर्गे सर्वशक्ति जगन्माते शरणु शरणु शिवे गौरी रक्षि सिंह सुखदाते ಮಂಗಳವಾರ ಸುಮಂಗಲಿಯರು ನಿನ್ನಯ ನಾಮವ ಭಜಿಸುವರು 9 ವಾರ ವ್ರತವಿರಲು ದೊರಕುವುದು ಇಷ್ಟಾರ್ಥಗಳು ಶರಣು ಶರಣು ಜಯ ದುರ್ಗೆ ಸರ್ವಶಕ್ತಿ ಜಗನ್ಮಾತೆ ಶರಣು ಶರಣು ಶಿವೆ ಗೌರಿ ರಕ್ಷಿಸಿಂಹ ಸುಖದಾತೆ ರಕ್ಷಿಸುವವಳು ನೀನೆ ಶಿಕ್ಷಿಸುವವಳು ನೀನೆ ಅಣು ಅಣುವೆಲ್ಲ ತುಂಬಿಹೆ ನೀನು ಕೋರಿಕೆ ಕರುಣಿಸೋ ಕಾಮಧೇನು ಜಯ ಶಿವ ಶಂಕರಿ ಜಯ ಅಭಯಂಕರಿ ಜಯ ಜಯ ಪ್ರಳಯಂಕರಿ ಜಯ ಶಿವೆ ಶಾಂಭವಿ ಜಯ ನಟಿ ಭೈರವಿ ಜಯ ಕಾದಂಬರಿ ಜಯ ಶ್ವೇತಾಂಬರಿ ಜಯ ಮಾತಂಗಿನಿ ಆನಂದದಾಯಿನಿ ಜಯ ಜಗದಂಬೆ पुण्य स्वरूपिणी ओम जगज्जननी माता भवानी ओम जगज्जननी माता भवानी आदिशक्ति मण्डिं देवताभ्युं नमो नमः गीतपूर्वक ध्यान मंत्र समाप्तिं करोमि अरह ओम प्रकाव्यमुशने बभ्रुवाणाम् देवो देवानं जनिमा विभक्ति महिव्रतश्युचि बन्ध पावकः पदावराह अभ्येतरे बन्धा आदिशक्ति मण्डिं देवताभ्युं नमः कदली फलरसेन स्थापयामि प्रताश्विने पवमानधीजो दिव्या अस्त्रग्रन्भयसादरे मणि प्रान्ता ऋषयः स्थाविरीरस्त्रक्षतये त्वाम् रुजन्त्रपिशाणवेदसः आदिशक्ति मण्डिं देवताभ्युं नमः द्राक्षाफलरसेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि अस्त्रक्षतप्रवाचिनो गव्या सोमासश्वया शुक्रासो वीरयश्रवः आदिशक्ति मण्डिं देवताभ्युं नमः कर्जूरफलरसेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि हरः ओम् आग्राः समुद्रप्रथमे विधर्मं जनयन् प्रजाभुवनस्य राजाः वृषापवित्रे अधिसानो हव्यीं बृहस्सोमो बहुरुदि सुवानहिन्दुः आदिशक्ति मण्डिं देवताभ्युं नमः यथाशक्ति तथा भक्ति वनभक्ति पूर्वकेन द्राक्षाफल खर्जूरफल कपित्थफलरसेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि ध्यान आवाहनादि षोडशोपचार पूजां भवेयुः त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्म पाप संहारम् एकबिल्वम् शिवार्पणम् हरः ओम् अन्नदानवा त्वरयदिरो नानो नन्नदु यन्नदिरो अन्नदानवा त्वरयदिरो नानो नन्नदु यन्नदिरो उन्नति साधिಸಿ ಹಗಲಿರುಳು ದೀನಾನಾಥನ ಮರೆಯದಿರೋ ಶಿವ ಶಿವವೆಂದರೆ ಭಯವಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ
ದಾನವೇ ಜಗದೊಳು ತಪವಯ್ಯ ಧ್ಯಾನವೇ ಜನಕರ ತಪವಯ್ಯ ಅಪಕಾರವನಿ ಮಾಡಿದರೆ ಕೈಲಾಸವದು ಸಿಗದಯ್ಯ ಶಿವ ಶಿವ ಎಂದರೆ ಭಯವಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಶಿವನಾಮಕ್ಕೆ ಸಾಟಿ ಬೇರಿಲ್ಲ ಆದಿಶಕ್ತಿ ಜಗನ್ಮಾತೃಕೆ ವನ್ಯಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಕರ್ಪೂರ ಮಂಗಳ ಕೃತದೀಪಂ ದರ್ಶಯಾಮಿ ಧೂಪದೀಪಾನಂತರೆ ಆಚಮನೀಯಂ ಸಮರ್ಪಯಾಮಿ ಯೋ ವೇದಾಂ ಬ್ರಹ್ಮಣಾ ವೇದಾಮೃತೇನಾವೃತಾಂಬುರೆ ತಸ್ಮೈ ಬ್ರಹ್ಮ ಚ ಬ್ರಹ್ಮಾ ಚ ಆಯುಕ್ಕೀರ್ತಿಂ ಪ್ರಜಾಂ ದದುಃ ಇತಿ ನಿರ್ಮಾಲ್ಯ ವಿಸರ್ಜನಂ ಕರೋಮಿ ಅರಹ ಓಂ ತ್ರಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನಂ ಉರ್ವಾರುಕಮಿವ ಬಂಧನ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾಹಾತೋ ಆದಿಶಕ್ತಿ ಮಣ್ಣಿಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಊರ್ವಾರುಕಫಲಾಭಿಷೇಕೇನ ಸ್ಥಾಪಯಾಮಿ ಮೂಲಮಂತ್ರೇಣ ಶುದ್ಧೋದಕೇನ ಸ್ಥಾಪಯಾಮಿ ತ್ರ್ಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನಂ ಉರ್ವಾರುಕಮಿವ ಬಂಧನ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾತ್ ಆದಿಶಕ್ತಿ ಮಣ್ಣಿಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಊರ್ವಾರುಕಫಲಾಭಿಷೇಕೇನ ಸ್ಥಾಪಯಾಮಿ ಮೂಲಮಂತ್ರೇಣ ಶುದ್ಧೋದಕೇನ ಸ್ಥಾಪಯಾಮಿ ಓಂ ತ್ರಯಂಬಕಂ ಯಜಾಮಹೇ ಸುಗಂಧಿಂ ಪುಷ್ಟಿವರ್ಧನಂ ಉರ್ವಾರುಕಮಿವ ಬಂಧನ ಮೃತ್ಯೋರ್ಮುಕ್ಷೀಯಮಾಮೃತಾತ್ ಆದಿಶಕ್ತಿ ಮಣ್ಣಿಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಊರ್ವಾರುಕಫಲರಸೇನ ಸ್ಥಾಪಯಾಮಿ ಮೂಲಮಂತ್ರೇಣ ಶುದ್ಧೋದಕೇನ ಸ್ಥಾಪಯಾಮಿ ಅರಹ ಓಂ ಪ್ರಜಾಪತಿರ್ವಯೇತಾನಿ ಪಕ್ಷ್ಮಾಣಿ ಯದಕ್ಷವಾಲ ಐಕ್ಷವೇತಿರಸ್ತೆ ಯದಕ್ಷವಾಲಃ ಪ್ರಸ್ತರಾ ಭವತ್ಯೇಕ್ಷವೇತಿರಸ್ತೆ ಆದಿಶಕ್ತಿಂ ಮಣ್ಣಿಂ ದೇವತಾಭ್ಯಂ ನಮಃ ಇಕ್ಷೋಕಾಂಡಫಲರಸೇನ ಸ್ಥಾಪಯಾಮಿ ಮೂಲಮಂತ್ರೇಣ ಶುದ್ಧೋದಕೇನ ಸ್ಥಾಪಯಾಮಿ आपो वा इदमासं सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवत तस्यान्तर्मनसि कामः समवर्तत इदगं सृजेयम् इति पवित्रं ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्तातनोर्नं तदामो अश्नुते श्रुता सहित्व अन्तः समाशत आदिशक्ति मण्डिं देवताभ्यं नमः नारिकेल आम्लोदकफलाभिषेकेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि हरः ओम् अभ्यञ्जनमभ्यञ्जन्यायता भागमे वैनाहं प्रीणाते आदिशक्ति मण्डिं देवताभ्यं नमः सुगन्धतैलाभिषेकेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि हरः ओम् अन्नं ब्रह्मेति विजनात अन्नादेव कल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ते अन्नं प्रयत्यं विषं विषं धीते आदिशक्ति मण्डिं देवताभ्यं नमः परमानेन स्थापयामि दयामया गुरु करुणामया करुणामया गुरु प्रेमामया परमस्वरूपनुतारं ते हरियनुबन्धिरुमेकं ते वलिदरे पावननवनं ते संसारदभयावलिलं ते दयामया गुरु करुणामया करुणामया गुरु प्रेमामया आदिशक्ति मण्डिं देवताभ्यं नमः कर्पूरमङ्गल उर्वदीपं दर्शयामि धूपदीपानन्तरे आचमनीयं समर्पयामि हरः ओम् अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टप्छन्दः अघोर ऋषिः सङ्कर्षणमूर्तिस्वरूप योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता
अग्निकृतजनमायामिष्टिकायागुम् शुतरुद्रे ये जपाभिषेके चर्विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टवस्तिस्रः पङ्क्तयः सप्तानुष्टवो द्वे जगत्य पार्वती परमेश्वर आदिशक्ति मण्डिम्ब देवता प्रत्यर्थे शुतरुद्रे ये जपाभिषेके चर्विनियोगः अग्निहोत्रात्मने अङ्गुष्टाभ्यं नमः दर्शपूर्णमासात्मने तर्जनीभ्यं नमः चातुर्मास्यात्मने मध्यमाभ्यं नमः निरोढवशबन्धात्मने कवचायहं ज्योतिष्ठोमात्मने नेत्रत्रयाय औषध सर्वकृत्वात्मने अस्त्राय पटाय मृदयान्यासः ॐ भूर्भुवस्सवरोमिति दिग्बन्धः ध्यानम् आदिशक्ति मण्डिम्ब देवताभ्यं नमो नमः भस्माभिषेकेन स्थापयामि सुवर्णगन्धोदका चन्दोदकफलाभिषेकेन स्थापयामि मूलमन्त्रेण शुद्धोदकेन स्थापयामि हरः ॐ आपातालनभस्थलां तपोवन ब्रह्माण्डमाविस्फुर ज्योतिस्फोटिकलिङ्गमौलिविलस पूर्णिं ध्रुवान्तामृतैः हस्तकाप्लुतमेकवारमनिशं रुद्रानुवाकाञ्जपम् ध्याये दीप्सितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहावसित इमरुच वासमाना भुजङ्गैः कण्ठे कालकपर्दकलिताम् शशिकलास्तण्डकोदण्डहस्ताः वृक्षा रुद्राक्षघोषा सुदलितविभवान् शाम्भवा मूर्तिभेदाः रुद्राः श्रीरुद्रसूक्ताम् प्रकटितविभवान् प्रयच्छन्त सौख्यम् शुद्धस्फटिकसङ्काशम् शुद्धविद्यप्रदायकम् शुद्धपूर्णचिदानन्दम् सदाशिवमहं भजे अरहवाम् शञ्च मे मयश्च मे प्रियम् च मे नु कामश्च मे सोमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे दत्ता च मे क्षेमश्च मे हृदिश्च मे विश्वम् च ॐ शान्ति शान्ति शान्तिः आदिशक्ति मण्डिम्ब देवताभ्यं नमः यथाशक्ति तथा भक्ति मनभक्तिपूर्वकेन पूजां च करिष्ये जगन्माते शाम्भवी सौभाग्यदायिनी शान्तस्वरूपिणी सर्वसाक्षिणी भगवती सुरवल्लभे सर्वमङ्गले कलिकल्मषनाशिनि देवी अमृतेश्वरी कलिकल्मषनाशिनि देवी अमृतेश्वरी देवी भवानी दुर्गे अन्नपूर्णेश्वरी सर्वसिद्धिदायिनी माता महेश्वरी परब्रह्मरूपिणी शान्तिदातृदायिनी प्रत्यङ्गिरात्मिके मण्डिम्ब देविये प्रत्यङ्गिरात्मिके मण्डिम्ब देविये आदिशक्ति जगन्मातृके ಎಲ್ಲರ ಮಕ್ಕಳ ತಾಯಿ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯ ಪರಿಪಾಲಕಿ ನಂಬಿ ಬಂದಂತಹ ಭಕ್ತಾದಿಗಳನ್ನ ಸ್ಮರಿಸಿ ರಕ್ಷಿಸಿ ಕಾಪಾಡುವಂತಹ ಮಣ್ಣಿಮ್ಮ ದೇವಿಯೇ ನಮೋ ನಮಃ ಶಿರಸಾಷ್ಟಾಂಗ ನಮಸ್ಕಾರಂ ಕರೋಮಿ ಜಯ ಮಂಗಳಂ ಜಯ ಜಯ ನಮಃ ಪಾರ್ವತಿ ಪದಯೇ ಹರ ಹರ ಮಹಾದೇವ ಹರ ನಮಃ ಪಾರ್ವತಿ ಪದಯೇ ಹರ ಹರ ಮಹಾದೇವ ಶಿವ ನಮಃ ಪಾರ್ವತಿ ಪದಯೇ ಹರ ಹರ ಮಹಾದೇವ ಆದಿಶಕ್ತಿ ಮಣ್ಣಿಮ್ಮ ದೇವಿ ಮಾತಾ ಕೀ ಜೈ ಸರ್ವೇ ಜನಾಃ ಸುಖಿನೋ ಭವಂತು ಸಮಸ್ತಾ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು ಭವಂತೋ ಮಹಂತಾನುಗೃಣ್ವಂತು ತಥಾಸ್ತು ಇಷ್ಟಾರ್ಥಕಾರುಣ್ಯ ಸಿದ್ಧಿರಸ್ತು ದೀರ್ಘಮಾಯುಃ ಇಷ್ಟವರ ಪ್ರಸಾದ ಸಿದ್ಧಿರಸ್ತು ದೀರ್ಘಮಾಯುರಸ್ತು हरः ओं नमो भगवते रुद्राय हरः ओं नमस्ते रुद्रमन्यभावतो दैशवे नमः
नमस्ते अस्तु तन्वने बाहुभ्यामुदते नमः यातैष शिवतमा शिवं बभूवते तनुः शिवा शरव्याया तपतया नो रुद्रं मृडयाम् याते रुद्रशिवा तनोरघोरा पापकाशिनीम् तया नस्तनवाशन्तमया गिरिशं तापि चाकशीहीम् यामिशं गिरिशं दास्ते विवर्ष्यस्तवे शिवां गिरित्रतां कुरुमाहिगं सिहे पुरुषं जगतो शिवेन वदसात्वा गिरिशास्ता वदामसिं यतानः सर्वमिज्जगदेक्ष्मकं समरासतो अद्य वोचादिवक्तः प्रथमो देव्याभिषको अहीकं स सर्वान् संवयन् सर्वास्तां यातु धान्यः असौ यस्तारो अरुणावतवभ्रस्तमङ्गलः एचेमागं रुद्राभितो दीक्षो चिता सहस्रशो वैशाखं एडहेमहेम् असौ यावसर्पदी नीलग्रीवो विलोहिताः उदैनं गोपादृशन्नदुषन्नदहार्यः उदैनं विश्वभूतानि सुदृष्टा मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेरुषेयम् अतो ये अस्या सत्त्वानोऽहं दिव्योगरं नमः प्रमुञ्चादन्वस्वा उभयोरात्मयोज्या शास्तते अस्त इषवः परादा भगवो वप अवदत्यादनस्वगं सहस्राक्षाशते शते ॐ विशीर्षल्यानामुका शिवो नः समना भव युज्यं तरकवर्दिनो विशल्यो बाणवागम्बुता आनेशन्नस्येषव आपरस्याविषं गतिः याते एतरमे दुष्टम अस्ते बभोवते नरः तयास्मान् विश्वतस्वामयक्ष्मया परिभुजा नमस्ते अस्मायुधाय नर्तदाय दुष्टमे उभाभ्यामतते नमो बाहुभ्यां तव तन्वने परिते तन्वनो येतिरस्मां नुषक्त विश्वतः अतो या इषुतिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः अरहवाम् अग्ना विष्णा सजोषसेमा वर्धन्तु वाङ्गिनः त्वं नैर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे देतिश्च मे ग्रतश्च मे स्वरश्च मे शोकश्च मे सारश्च मे नोतिश्च मे धुमश्च मे बाणश्च मे बाणः मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे वोजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परागंसि च मे शरीराणि च मे इति प्रथमोऽनुवाकः प्रथमोऽनुवाकेन षोडशोपचार पूजां भवेयुः अरह ॐ नमो भगवते रुद्राय अरह ॐ नमः सहमानाय निर्व्याधिना आव्याधिनीनानां पतये नमो नमः ककुबाय निशंगिने स्तेनानां पतये नमो नमः निशंगिना इषुतिमते तस्कराणां पतये नमो नमः वंचते परिवंचते स्थायोनां पतये नमो नमः ऋचेरवे परिचरायुरण्यानां पतये नमो नमः सृकाविभ्यो जिगागं सद्यो मुष्णतां पतये नमो नमः असिमद्भ्यो नक्तं चरद्भ्यः प्रकृन्तानां पतये नमो नमः अस्यद्भ्यो विद्याद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्राद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावाद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः अरह ॐ शञ्च मे मयश्च मे प्रियं च मे लोकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मे मृतं च मे यक्ष्मं च मे नामायश्च मे जीवादुश्च मे दीर्घायत्वं च मे अनमित्रं च मे अभयं च मे
सुखं च मे शयनं च मे सोषा च मे सुदिनं च मे इति स्तुतयोनुवाकः स्तुतयोनुवाकेन षोडशोपचारपूजां भवेयुः। हरः ओं नमो भगवते रुद्राय नमो आव्यादिनेभ्यो विद्यन्तिभ्यश्च वो नमो नमो गुणाभ्यस्त्रगम्मदिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपदिभ्यश्च वो नमो नमः व्रातेभ्यो रातपदिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरोपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतेभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहितृभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुंजिष्टेभ्यः निषादेभ्यश्च वो नमो नमः चक्षुद्वादन्वाभ्यश्च वो नमो नमः मृगेभ्यश्वनिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः हरः ओर्च मे सुन्दृता च मे भयश्च मे रसश्च मे मधु च मे सद्दिश्च मे सपेतिश्च मे ऋषिश्च मे रुष्टिश्च मे चैत्रं च महोद्यद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभोचा मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णधरं च मे क्षुतिश्च मे भूयावश्च मे अन्नं च मे अक्षुश्च मे रीयायश्च मे यावाश्च मे माशाश्च मे दिलाश्च मे शिरसाष्टांग नमस्कारं करोमि निर्माल्य विसर्जनम् हरः ओं नमो भगवते रुद्राय नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च क्षितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरिशाय च शिखिरिष्टाय च नमो मेदुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो रुद्राय च संरुद्वने च नमो अग्र्याय च प्रथमाय च नमो आशवे चाचिराय च नमः शीघ्रियाय च शिव्याय च नमो वोर्म्याय च वस्वम्याय च नमः स्रोतस्याय च दीप्याय च हरः ओं आश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शेषं च मे तपोश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुदश्च मवोषधयश्च मे कृष्णभत्यं च मे कृष्णभत्यं च मे गाम्याश्च मे पशवहरण्याश्च यज्ञेन कल्पन्ता वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेमश्च इतिश्च मे गतिश्च मे पञ्चमोऽनुवागः पञ्चमोऽनुवागेन षोडशोपचारपूजां भवेयुः। हरः ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं निर्वाणं विभूतिं धारयामि दिव्यपरिमलगन्धं धारयामि अलङ्करणार्थे अक्षतां समर्पयामि नानाविधात्मक परिमलभद्रपुष्पाणिं समर्पयामि। हरः ओं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी गौरी नारायणि नमोऽस्तुते। कर्पूरमङ्गलकृतदीपं दर्शयामि धूपदीपानन्तरे आचमनीं समर्पयामि शिरसाष्टाङ्ग नमस्कारं करोमि। हरः ओं नमो भगवते रुद्राय हरः ओं नमो द्वन्द्वव्याय च हनम्याय च नमो कृष्णवे च ब्रह्मृषाय च नमो दूताय च प्रहिताय च नमः निशंगिणे चेषुधिमते च नमः तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः
श्रुत्याय च पत्याय च नमः काट्याय च निप्याय च नमः सोद्याय च गरस्याय च नमो नाद्याय च वैशन्ताय च नमः वर्ष्याय च मेघ्याय च नमः विद्युत्याय च इन्द्रियाय च नमो वास्तव्याय च वास्तुपाय च अरहवं नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वदाय च दूरे वदाय च नमः अन्ध्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कोल्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतर्याय च ताद्याय च नमः शुष्ट्याय च हेम्याय च नमः सिकत्याय च प्रहव्याय च अरहवं नमो भगवते रुद्राय अरहवम् इद्मश्च मे बर्हिश्च मे वेदिश्च मे विष्णुयाश्च मे श्रुतश्च मे च वसाश्च मे ग्रावाणश्च मे स्वरवश्च उपरावाश्च मे हवीशवणे च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतभृश्च महारवणीयश्च मे अग्निन्द्रम् च मे अविर्धानम् च मे बृहश्च मे सदश्च मे पुरुडाशाश्च मे पचताश्च मे वृतश्च मे स्वगाकारश्च मे इति अष्टमोऽनुवाकः अष्टमोऽनुवाकेन षोडशोपचारपूजाम् भवेयुः अरहवों नमो भगवते रुद्राय अरहवों नमो हिरण्याय च प्रपत्याय च नमः केकं शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ट्याय च रुह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गौहरेष्टाय च नमः हृदयाय च निविष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः श्लोष्ट्याय च ॐ अपगुरुमाणाय च विघ्नते च नमः अक्किदते च प्रक्किदते च नमः वक्किरिकेभ्यो देवानामृतयेभ्यो नमः विक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिरत्केभ्यः आमिवत्केभ्यः देवानामृतयेभ्यः अरहवम् ॐ नमो भगवते रुद्राय अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे द्यौश्च मे शक्वरीरङ्गुलय दिशश्च मे यज्ञेन कल्पन्ता प्राणो यज्ञेन कल्पन्ता व्यानो यज्ञेन कल्पता यज्ञेन कल्पता साम च मे सोमश्च मे यजश्च मे दीक्षा च मे सोमश्च मे यजश्च मे दीक्षा च मे तपश्च मरुतं च मे व्रतं च मे अहोरात्रो रुष्ट्या बृहदन्तरं च मे यज्ञेन कल्पेता इति नवमोऽनुवाकः नवमोऽनुवाकेन षोडशोपचारपूजां भवेयुः आदिशक्तिमन्यं देवताभ्यं नमः कर्पूरमङ्गलकृतदीपं दर्शयामि अरहवं नमो भगवते रुद्राय
द्रापे अन्तसस्पदे दरिद्रम् नीललोहिता येषाम् पुरुषाणमेषाम् पशूना भावेर्मारोमो येषाम् किञ्चन ममतो या ते रुद्र शिवा तनुः शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृडजीवसे तया नो मृडजीवसे इमागम् रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यतारश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रतनोमयस्क्रगे क्षयद्वीराय नमसा विधेमते यच्चम् च योश्च मनोराय चेपिता तदश्यामा तव रुद्रप्रणीतौ मानमहान्तमुदमानो अर्वकम् मानवक्षन्तमुदमानवक्षितम् मानवदिः पितरम् मोतमातरम् प्रियामानस्तनवः रुद्रारीरिषः मानस्तकेतनये मानहायुषे मानकोशमान अश्वेश्वरीरिषः वीरन्मानो रुद्रपामितो वदीर्ह विश्वन्तो नमसा विधेमते आराप्ते गोग्नवोदपोरशग्नेः क्षयद्वीराय प्रवरामहे मतिम् यथा नश्यमसद्विपदेशम् चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातरम् मृडानो रुद्रतनामयस्त्रदे क्षयद्वीराय नमसा विधेमते यच्चम् च योश्च मनुराय चेपिता तदश्यामा तव रुद्रप्रणीतो मानावदिः पितरम् गौतमातरम् प्रियामानस्तनवः रुद्रारीरिषः मानस्तोकीतनये मानहायुषे मानाघोषमान अश्वेशुरीरिषः वेदन्मानो रुद्रवामिका वदीर्ह विश्वन्तो नमसा विधेमतेम् आरात्ते गोग्नावोदपोरुषग्नेः क्षयद्वीराय नमस्मेते हस्त रक्षा च न अधि च देवा गृह्यादचारश्मर्म यच्चाभिवर्हा स्वहेषु तम् गर्तसतम् युवानम् मृगन्न भीमामुपहत्तमग्रम् मृडाचरित्रे रुद्रस्तवान अन्यम् ते अस्मन्निवपन्तो सेनाः परिणे रुद्रस्य हेतुर्वणक्त परित्वेषस्यादुर्मतिरगायोः अवस्तिरा भगवस्त्वनुष्वामेध्वस्तोकाय तनयायम् मृडया मे दुष्टमा शिवतमा शिवो नः समना भव परमे रुक्षहायुधम् निदायुक्प्रत्युम् वसनः चरपिनाकम् बिभ्रतागहे विकिरितविलोहिता नमस्ते अस्त भगवः यास्ते सहस्रकम् एतयोन्यमस्मन्निमपन्तधाः सहस्राणि सहस्रदा बाहवस्तव एतयः तासामीशान भगवत्पराचीना मुखाकृते अरहवाम् गर्भाश्च मे वत्साश्च मे द्रविश्च मे द्रवी च मे दित्यावाश्च मे दित्योयी च मे पञ्चाविश्च मे पञ्चावी च मे ध्रुवस्सश्च मे त्रिवत्सा च मे तुर्यावाच्च मे तुर्योयी च मा षष्ठावा च मे षष्ठोयी च मा वुक्षा च मे वुषा च म ऋषभश्च मे मेनड्वान् च मे धेनुश्च मायुर्यज्ञेन कल्पता प्राणो यज्ञेन कल्पता व्यानो यज्ञेन कल्पताम् पानो यज्ञेन कल्पता व्यानो यज्ञेन कल्पता चक्षुर्यज्ञेन कल्पशा श्रोत्रम् यज्ञेन कल्पता मनो यज्ञेन कल्पता वाग्यज्ञेन कल्पता यज्ञो यज्ञेन कल्पेता इति दशमोऽनुवागः दशमोऽनुवागेन षोडशोपचारपूजाम् भवेयुः आदिशक्ति मण्डिम् देवताभ्यं नमः कर्पूरमङ्गलकृतदीपं दर्शयामि धूपदीपानन्तरे आचमनीं समर्पयामि शिरसाष्टाङ्गनमस्कारं करोमि हरः ओं नमो भगवते रुद्राय
सहस्राणि सहस्रशो ये रुद्रादिभूम्याः तेषां सहस्रयोजनेव धन्वानि तन्मसे अस्मिन् महत्यर्णवे अन्तरिक्षे भवादे नीलग्रीवाशितिकण्ठाः शर्वादक्षमाचराः नीलग्रीवाशितिकण्ठा विवगं रुद्रावुपश्चिताः ये रुक्षेषु तस्मिन् जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखास ततर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पदां प्रतिरक्षया ऐलभृदायौविदः ये तीर्थानि प्रतरन्ति स्त्रकावन्तो निशङ्गिणः यायेतावन्तस्ता भूयागंसश्च दिशो रुद्रावितस्तिरे येषां सहस्रयोजने वा तन्वानि तन्मसे नमा रुद्रेभ्यो ये पृथिव्याः ये अन्तरिक्षे ये दिवे येषानन्दं वातो वर्षामिषवस्तेभ्य दश प्राचीनदश दक्षिणादशा प्रदेशोर्ध्वास्तेभ्य नमस्ते न मृडयन्तु तेयं विष्णायस्तनाद्वेष्टितं वाजं वेदधामे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनामृत्यामुक्षीयममृताः या रुद्राग्नयाप्सयावोषदेश या रुद्राविवेशा तस्मै रुद्राय नमो अस्त अयं मे अस्त भगवान् अयं मे भगवत्तरः अयं मे शिवाविमर्शनः एते सहस्रमयतं पाशं मृत्युर्मर्त्याय हन्तवे तानिघ्नस्या सर्वानमयजामहे ॐ मृत्युवे स्वाहा ॐ मृत्युवे स्वाहा ॐ नमो भगवते रुद्राय शम्भवे मृत्युर्मे पाहे सदाशिवो रुद्राभिषेको अस्तु अमृताभिषेको अस्तु रुद्राध्याय मूलमन्त्रेण समाप्तिं करोमि अरहव एका च मे त्रिस्र च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे नवविंशतिश्च मे एकात्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च पितश्च कृतश्च सुवश्च मूर्धा च विष्णुयाश्चान्त्यायनश्च भुवनश्च भुवनश्चाधिपतिश्च अरहव इडादेवावोर्मार्नो यज्ञानि बृहस्पते दत्तामदानुशकं षद्विषे देवासो उक्तवाचः पृथिवी मातर्मामाहि गंसर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासकं शोषुषेण्याः वनश्येभ्यस्तं मादेवावन्त शोभायेतरो न मदन्तो ॐ शान्ति शान्ति शान्तिः रुद्राध्याय चमकाध्याय मूलमन्त्रेण समाप्तिं करोमि हरः ॐ नमो भगवते रुद्राय सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातो सभूमिं विश्वतो ऋत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहते एतावानस्य महिमा अतो जायागुंश्च पूरुषः पदोऽस्येह भवात् पुनः
ततो विश्वज्ञक्रामतो शासनः न शने अभि तस्माद्विराड जायत विराजो अधिपौरुषः स जातो अत्यरिच्यत कश्चिद्भूमिमतो पुरः आदिशक्तिमण्डिम् देवताभ्यो नमः ताभ्या आसीदन्तरिक्षम् कृष्णायो समवर्तत पद्भ्यामो निर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवते ताभ्या आसीदन्तरिक्ष श्रेष्ठोजो समवर्तत पद्भ्यामोर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्त्वपारे सर्वाणि रूपाणि विचित्य वीरः कामानि कृत्वा अभिवदन्यदास्ते दाता पुरस्ताद्यामुदा जहार शक्रः प्रविद्वा मृदितश्च तस्त्रः तमेवम् विद्वानमृत इह भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजम् तदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानस्य चन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्य सम्बोध पृथिवैरसाः च विश्वकर्मणः समवर्ततावे तस्य त्वष्टा विदद्रोपमेति तत्पुरुषस्य विश्वमाजनमग्रे ॐ वेदाहमेतम् पुरुषम् महान्तम् प्रजापतिस्तरति गर्भे अन्तः अजायमाना बहुधा विजायते तस्य धीराः परिजानन्ति योनिः परीचीनापदमित्यन्ति वेदसः यो देवेभ्यो आतपति यो देवानाम् पुरोहितः पूर्वो यो देवीभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तब्रुवन्न यस्त्वैवम् ब्राह्मणो विद्यातो तस्य देवा असन्वशे क्रीस्तते लक्ष्मीश्च भक्त्या आहारात्रे पार्श्वे अश्विनो व्याप्तम् इष्टम् मनिषाण अमम् मनिषाण सर्वम् मनिषाण ॐ तच्चयोरारुणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगात भेषजम् शं नास्तद्विपदेः शं चतुष्पदे ॐ सहना भवतु सहनो भुनक्तु सह वीर्यम् करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सुशान्तिर्भवतु भगवान् सर्वात्मका सुप्रीता सुप्रसन्ना आदिशक्तिमण्डिम् देवता प्रत्यर्थम् यथाशक्ति तथा भक्ति मनभक्तिपूर्वकेन रुद्राभिषेक प्रत्यर्थम् पुरुषसूक्तमूलमहामन्त्रेण शुद्धोदकस्नानम् समर्पयामि। अरहवम् ब्रह्ममुरारिसुरार्चितलिङ्गम् निर्मलभाषित शोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गम् बुद्धिविवर्धन कारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम्
कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गम् पङ्कजहारसुशोभितलिङ्गम् सञ्चितपापविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् देवगणावलिसेवितलिङ्गम् भावैर्भक्तिभिरेव च लिङ्गम् दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलपरिवेष्टितलिङ्गम् सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदम् पुण्यम् यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः ಆದಿಶಕ್ತಿ ಜಗನ್ಮಾತೃಕೆ ಎಲ್ಲರ ಮಕ್ಕಳ ತಾಯಿ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯ ಪರಿಪಾಲಕಿ ನಂಬಿ ಬಂದಂತಹ ಭಕ್ತಾದಿಗಳನ್ನ ಸ್ಮರಿಸಿ ರಕ್ಷಿಸಿ ಕಾಪಾಡುವಂತಹ ಮಣ್ಣೆಮ್ಮ ದೇವರ ಪಾದಕಮಲಗಳಿಗೆ ಶಿರಸಾಷ್ಟಾಂಗ ಭಕ್ತಿ ಪೂರ್ವಕ ಓಂ ಶರಣು ಶರಣಾರ್ಥಿಗಳ ಶಿರಸಾಷ್ಟಾಂಗ ನಮಸ್ಕಾರಂ ಕರೋಮಿ ಸರ್ವೇ ಜನಾಃ ಸುಖಿನೋ ಭವಂತು ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು ಭವಂತಾಮಹಂತಾನುಗೃಣ್ವಂತು ತಥಾಸ್ತು।